श्रीदुर्गासहस्रनामस्तोत्रम्। भैरव उवाच। अधुना शृणु वक्ष्यामि दुर्गा सर्वस्वमेश्वरी रहस्यं सर्वदेवानां दुर्लभं जन्मिनामपि। श्रीदुर्गा तत्त्वमुद्दिष्टं सारं त्रैलोक्यकारणं मन्त्रनाम सहस्रं च दुर्गाया पुण्यदं परं। यत्पठित्वा शिवे धृत्वा देवी नाम सहस्रकम् अश्वमेधायुतं पुण्यं लोके सौभाग्यवर्धनं श्रेयस्करं विश्ववन्द्यं सर्वदेव नमस्कृतं। गुह्यं गोप्यतमं देवी पठनात् सिद्धिदायकम्। अस्य श्री दुर्गा सहस्रनामस्तोत्रस्य श्री महेश्वर ऋषिः, अनुष्टुप् छन्दः, श्री दुर्गा देवता, दुं बीजं, ह्रीं शक्तिः, ॐ कीलकं, धर्मार्थकाममोक्षार्थे सहस्रनाम पाठे विनियोगः। ॐ ह्रीं तुं दुं जगन्माता भद्रिका भद्रकालिका प्रचण्डा चण्डिका चण्डी चण्डमुण्डनिषूदनी अनुसूया त्रुटिस्तारा कृत्तिका कुब्जिकालया प्रलय स्थिति सम्भूतिर्विभूति भयनाशिनी महामाया महाविद्या मूलविद्या चिदीश्वरी महालसा मदोत्तुङ्गा मदिरा मदनप्रिया अलिव्याळप्रशु पुण्या पवित्रा परमेश्वरी आदिदेवी कलाकान्ता त्रिपुरा जगदीश्वरी मनोन्मना महालक्ष्मी सिद्धलक्ष्मी सरस्वती सरित्कादम्बरी गोदा गुह्यकाली गणेश्वरी गणाम्बिका जया तापी तपना तापहारिणी तपोमयी दुरालम्बा दुष्टग्रह निवारिणी दुःखघ्नि सुखदा माध्वी परमामृत सुसुरा सुधा सुधांशु निलया प्रलया नल सन्निभा समस्त सम्पदं भोज विलया कलिकालया विद्येश्वरी विश्वमयी विराट छन्दो गतिर्मतिः धृतिश्च दाम्भिकी दोला लोपमुद्रा पटीयसी गरिष्ठारिष्टः दुष्टा कृशाकाशी कुलाकुला अकुलस्तापदन्यासा न्यासरूपा विरूपिणी विरूपाक्षा कोटराक्षी कुलकान्ता पराजिता अजिता कुलिका लम्पा लम्पटा त्रिपुरेश्वरी त्रितयी वेदविन्यासा संन्यासा सुमतिर्भया अभया सोर्मुखा देवी महौषधिरलम्बुसा चपला चन्द्रिका चण्डा चण्डमुण्डनिषूदनी चपलाक्षी मदाविष्टा मदिरारुणलोचना पुरी त्रिपुरसूरास्ता रमा रामा मनोरमा सन्ध्या सन्ध्या भ्रशीला च शाळश्यामा पयोधरा शशाङ्क मुकुटा श्यामा सुरसुन्दरलोचना विषमाक्षी विशालाक्षी वशा बागीश्वरी शिला मनशिला च कस्तूरी मृगनाभिर्मृगेक्षणा मृगारी वाहना साध्वी मानदा मत्तभाषिणी। नारसिंही वामदेवी वाम वाम श्रुतिप्रिया। पुण्या पुण्यगति पुण्या पुत्री पुण्यजनप्रिया। चामुण्डा उग्रमुण्डा च महाचण्डतमा उमा। तपस्विनी प्रभा ज्योत्स्ना महज्योतिस्वरूपिणी। सुरूपा सद्गति साध्वी सदा सद्रूपराजिता। सृष्टिस्थिति क्षमकरी श्याम श्यामोन्नतस्तनी। क्षोणी क्षयकरी क्षीणा सवस्था शिववल्लभा। दन्तुरा दाडिम प्रीतिर्दया दाम्भिकसूदिनी। राक्षसी डाकिनी योग्या योगिनी योगवल्लभा। कबन्धा कन्दरा कृत्या कृत्तिका कण्टकान्तका। कलङ्कारहिता काली कम्पा काश्मीरवल्लभा। काशी कीर्तिप्रदा काञ्ची काश्मीरी कोकिलस्वना। प्रभावती महारौद्री रुद्रपत्नी रुजापहा। रतिस्तुतिस्तुरी तुर्या तोतुला तलवासिनी। तपः प्रिया सरश्रेष्ठा पञ्चपुत्री यमस्वसा। यामि यमन्तका यम्या यमुना स्वर्णदी तडित्। नारायणी विश्वमाता भवानी पापनाशिनी। विगता विगत प्रश्ना कृशा कृष्टासि धारिणी। बारी बारा वरधरा वरदा वीरसूदिनी। वीरसुर्वामनाकारा दीर्घसूत्रा दयावती। दरी धनप्रिया धात्री धात्रिवल्ली महोदरी। गणेश्वरी गणा काञ्ची काञ्ची किङ्किणी घण्टिका। माया मायावती मत्ता प्रमत्ता प्रवरेश्वरी। पौरन्दरी शची सीता सीता तपस्वभावजा। स्वाभाविक गुणा गण्या गाम्भीर्य गुणभूषणा। सुती सूर्यकला सुप्ता सप्त सप्ततिरूपिणी। तेजस्विनी सदानन्दा सभा सन्तोषवर्धिनी। तर्पणा कर्षणा होता संकल्पा शुभमन्त्रिका। दर्भा द्रोणी कला शान्ता समिधा सुरवेदिका। धूम्राहुतिश्चरमतिश्चामी कररुचिश्चिता। दिव्या नलेश्वरी नीला काला नळसरस्वती। अपर्णा सुफला यज्ञा समया निभयामया। भीमस्वना भर्गशिखा भास्वती भास्करा विभा। विभावरी नदी नन्द्या नन्द्या वर्ता प्रवर्तिनी। पृथ्वीधरा विषधरा विश्वगर्भा प्रवर्तिका। विश्वमाया विश्वबाला विश्वम्भर विलासिनी। पुरगेशा पद्मनागा पद्मनाभ प्रसुप्रजा। तोरणा तुलसी दीक्षा दक्ष दाक्षायणी द्युतिः। संपुटा शयना शय्या शासना शमनान्तका। श्यामा कवर्ण शार्दूली षष्पनीतांशुवल्लभा। स्तुत्या प्रणीत नियति कम्पना कम्पहारिणी। चम्पकाभाधरा चीना दीन दीन जनप्रिया। वसुन्धरा वासवेशी वसुनाथा वटेश्वरी। समुद्रा संगमा पूर्णा तरला तरुवासिनी। पार्वती पामरी मान्या माननीया मधुप्रिया। माधवी मधुपालस्था मन्दिरा मन्दुरा मृगी। मुमूर्षा भरुषा रेवा रेवती रमणी रमा। रिद्धिहस्ता सिद्धिहस्ता अन्नपूर्णा महेश्वरी। अणुरूपा जगज्ज्योति समस्ता सुरघातिनी। गारुडी गगनालम्बा लम्बमानक च प्रिया। पीताम्बरा पीतपुष्पा पूतना गीतवल्लभा। बळाका जगदन्ता च जरा जय वरप्रदा। प्रीति कठोर बदना कराड रदना रमा। जिह्वा हस्ता च बगळा प्रणया विनय प्रदा। कीरी कराळ वपुषी शेमुषी मक्षिकामशी। उत्तीर्णा तर्णिका तीक्ष्णा श्लक्ष्णा कामेश्वरी शिवा। शिवा पत्नी सरोजाक्षी पद्महस्ता सरस्वती। तथ्या पथ्यकृतिरथ्या रथस्था विततस्वरा। महती रामिणी भागी शुचिहासा हरीश्वरी। हरिद्रत्नांशुलसिता लक्ष्मीनायक सुन्दरी। अम्बालिकाम्ब देवेशी अनघाग्निशिखाद्युतिः। अळषाड्पगतिश्चन्त्यानन्तानन्त गुणाश्रया। आद्या चादित्य सङ्काशा आदित्य कुलसुन्दरी। आत्मरूपाधिशमनि आदिमायादिदेवता। इन्द्रस्य सूरिनद्योतिरिनाग्निशशिलोचना। उमा उर्वी उर्भुजा उत्तङ्गा चोक्ष्यवाहना। उत्तङ्का चोत्तमा ध्येया उल्लासा चोरुगर्विणी। उष्मा ऊर्णा च गुर्वङ्गी ऊर्ध्वाक्षी ऊर्ध्वमस्तका। रिद्धिरचा च वर्णेशी ऋणहन्त्री च वार्तकी। ऋद्धिजा चारुवस्त्रा च ऋणिवासा महाणसा। ऋकारा ऋकरालीना ऋकार वरधारिणी। एणाङ्क मुकुटा चेह चारु चन्द्रकला कला। एकार गतिरैश्वर्य दायिनी चेश्वरी गात। ओंकार बीजरूपा च औत्रिकी बीजधारिणी। अम्बिका लम्पिका वाच अश्वरोद्गार रूपिणी। काली च भद्रकाली च कालिका कालवल्लभा। कदम्ब निलया कन्था काञ्ची मण्डन मण्डिता। कळङ्करहिता कूर्पा काञ्चनाभा करीरगा। कनका चणवासा च कारुण्या कुलमानसा। कुलस्था कौलिनी कुल्या कुरुकुल्ला कपालिनी। कपाल कुलनिर्विर्णा क्रीङ्कारा कञ्जलोचना। खञ्जनाक्षी खड्गधरा खेटकायुधभूषणा। खर्पराढ्या च खडः खेटिनी खेचरी खगा। खगायुधा खगगति खकाराक्षरभूषणा। गणाध्यक्षा गजगतिर्गणेश जननी गदा। गोधा गदाधर प्राज्या गगनेशी महिमला। घुर्घुरा घटभुर्घुर्का घुषणाभा घनेश्वरी। घनसार प्रिया साम्या घवर्ण ऋतभूषणा। चन्द्री चन्द्रसुता चार्वी चन्द्रिका चण्डनिस्वना। चञ्चरीका स्वना देवी चञ्चचामी कराङ्गदा। छत्रिका छुरिका छच्छा छत्रचामरभूषणा। झ्रीकारी जलजिह्वा च जृम्भिका जलयोगिनी। जटाजूटधरा जातिर्जाति पुष्पसमानता। जडेश्वरी जगध्येया जानकी जननी जटा। झञ्झा झरी झरस्कारी झरत् काञ्चिर किङ्किणी। झिण्टिका झम्पकृज्झम्पा झम्पत्रासनिवारिणी। न्यणुरूपान्यक्वहस्तान्यकराक्षरसम्मता। टङ्कायुधा महातथ्या टङ्करा करुणाटसी। ठक्कुरा ठत्कराठानी डिण्डिरवसना डळा। ढण्डा निळमयी डण्डा ढणत्कारकराढसा। णन्ता नणीणिनायुधा णवर्णाक्षरभूषणा। तरुणी तुन्दिळा तोदा तामसी तामसप्रिया। ताम्रानना ताम्रकरा ताम्राम्बरधरा तुला। तापत्रयहरा तापि तैलसक्ता तिलोत्तमा। स्थाणुपत्नी स्थली स्थूला स्थितिस्थैर्यधरा स्थूला। दन्तिनी दन्तुरा दामी देवकी देवनायिका। दमिनी शमिनी दण्ड्या दण्डहस्ता दुरानतिः। दुर्वारा दुर्गतिर्दाक्षी द्राक्षा द्रविडवासिनी। दूरस्था दुन्दुभिध्वाना दरदादरनाशिनी। दुःखघ्नी च दृगा द्रष्टा दया दाम्भिक्यनाशिनी। धर्म्या धर्मप्रसूर्धन्या धनदाधातृवल्लभा। धनुर्धरा धनुर्वल्ली धनुष्कवरदायिनी। धूमाली धूम्रवदना धूमश्री धूम्रलोचना। नळिनी नर्तकी नन्ता नङ्गा नळिनलोचना। निर्मला निगमाचारा निम्नगानगजानिमिः। नीलग्रीवा निरीहा च नीपोपवनवासिनी। निरञ्जना जनी जन्या निद्रालुर्नीरवासिनी। नटिनी नाट्यनिरता नवनीतप्रिया नीला। नारायणी निराकारा निर्लेपा नित्यवल्लभा। पद्मावती पद्मकरा पुत्रदा पुत्रवत्सला। परोत्तरा पुरी पाठा पीनश्रोत्रा पुलोमजा। पुष्पिणी पुस्तककरा पटुः पाटीरवाहना। पापघ्रीशम्पिनी पाली पली परमसुन्दरी। पिशाची च पिशाचग्नि पानपात्रधरा पुटा। पूर्णिमा पञ्चमी पौत्री पुरुरवरप्रदा। पञ्चयज्ञा पञ्चशरी पञ्चाशतमनुप्रिया। पञ्चाली पञ्चपुत्रा च पूर्णा पूर्णमनोरथा। फलिनी फलदात्री च फलहस्ता फणिप्रिया। फिरङ्गः स्फीतमति स्फीति स्फीतिमणिस्फुरा। वला माया वलस्तन्या बिल्लसेना बला बला। वगलेश्वर पूज्या च बलिनी वलवर्धिनी। बुद्धमाता बौद्धमतिर्बद्धा बन्धनमोचनी। भगिनी भगमाला च भगलिङ्गामृतस्रवा। भीमेश्वरी च भीरुण्डा भगेशी भगमर्षिणी। भगलिङ्गस्थिता भग्या भाग्यदा भग्यमालिनी। मत्ता मनोहरा मैना मैनक जननी मुरी। मुरली मानवी होत्री महस्वी जनमोदिता। मत्तमातङ्गगा माद्री मराळगतिरञ्चला। यज्ञेश्वरीश्वरी यज्ञ यजुर्वेद प्रियाश्रिता। यशोवती यतिस्था च यतिस्था यतिवल्लभा। यवनी यौवनस्था च यवा यक्षजनाश्रया। यज्ञसूत्रप्रदा ज्येष्ठा यज्ञभूर्युपमालिनी। रञ्जिता राजपत्नी च राजसूया फलप्रदा। रजोवती रजश्चित्रा राज्यदा राज्यवर्धिनी। राज्ञी रात्रिञ्चरेशानी रोगघ्नी त्रिपुरेश्वरी। ललिता लतिका लाप्या लोपा ललनलालसा। लाटीरद्रुमवासा च पाटीरद्रुमवर्तिनी। लङ्का ललज्जटा जूटा लङ्घिता सुरसुन्दरी। लोकेशा वरदालीया लयकर्त्री महालया। वेदिर्विमग्नवाणी च वेणा वेणुर्वनेश्वरी। वन्दमाना विवर्णाढ्या वाराही वीरमातृका। शङ्खिनी शङ्खवलया शङ्खायुधधरा शमा। शशिमण्डलमध्यस्था। शीतलाम्बुनिवासिनी। श्मशानस्था महाघोरा श्मशाननिलयेश्वरी। सिन्धुसूत्रधरा सत्र समस्ताकुलचारिणी। सप्तमी सात्विकी सत्त्वा सूत्रस्था सुरसूदिनी। सुरेश्वरी सम्पदाद्या समस्ताचलचारिणी। समादा संमति संमा सवना सवनेश्वरी। हंसी हरिप्रिया हास्या हरिन्नेता हराम्बिका। हेषा हटीश्वरी हीरा फलिनी फलदायिनी। हे हा हा हार बाहाळ हाळ हाळ हताशया। क्षेमा क्षेम प्रदा क्षामा क्षौमाम्बरधराक्षया। क्षिति क्षीरप्रिया लक्ष्या क्षितिभृत्तनयोक्षुधा। क्षत्रिणी ब्राह्मणी क्षेत्र क्षपाक्षबीजमण्डिता। लक्ष्यबीजस्वरूपा च क्षकराक्षरमातृका। दुर्गन्धनाशिनी दुर्वा दुर्गमा दुर्गनाशिनी। दुर्गा दुर्गार्तिनाशिनी ॐ ह्रीं दुं बीजमण्डिता। इति नाम सहस्रं तु मन्त्रगर्भं महाफलम्। दुर्गा या दुर्गतिहरं सर्वदेवा नमस्कृतम्। सर्वमन्त्रमयं दिव्यं देवदानवपूजितं। श्रेयस्करं महापुण्यं महापातकनाशनं। यः पठेत् पाठयेद्वापि शृणोति श्रावयेत् तथा। समाहापातकैर्मुक्तो देवदानवसेवितः। इह लोके सुखं भुक्त्वा परत्र त्रिदिवं व्रजेत्। दुर्गनाम सहस्रं तु मूलमन्त्रैकसाधनम्। अर्धरात्रे पठेद् वीरो मधुरं भवसेवितम्। त्रिवारं वर्मपूर्वं तु भवेद्वागीशसन्निभः। यः पठेद् देवी मध्याह्ने स्त्रीयुतो मुक्तकुन्तलः। तस्य वैरीकुलं त्रस्येत् दर्शनादेव नश्यति। दहनादिव देवेशि पतङ्गकुलमद्रिजे। यः पठेद् वेतसि मूले सायं पूजितभैरवः। तस्यास्य कुहराद्वाणी निसरेद् गद्यपद्यभाक्। यः पठेत् सततं देवी शयने स्त्रीरताकुला। स भवेद् वैरिविध्वंसी धनेन धनदोपमाः। वाग्भिर्वागीशसदृश कवित्वेन सितोपमाः। तेजसा सूर्यसङ्काशो यशसा सूर्यसन्निभाः। बलेन वायुतल्पो हि लक्ष्म्या गीर्वाणनायकाः। देवी किं बहुनोक्तेन स भवेद्भैरवोपमाः। स्तम्भनाकर्षणोच्चाट वशीकरणकक्षमाः। रवौ भुर्जे लिखेद्देवी निशीथे बाष्टगन्धकैः। संन्यस्तरे तु राजसै साधको मन्त्रसाधकाः। लिखित्वा वेष्टयेन्नाम सहस्रमणिमीश्वरी। श्वेतवस्त्रेण संवेष्ट्य लाक्षया परिवेष्टयेत्। सुवर्णरजताद्यैश्च वेष्टयेत् पीतसूत्रकैः। सम्पूज्य गुटिकां देवी शुभे निसाधकोत्तमाः। धारयेन्मूर्ध्नि बाबाहो गुटिकां कामदायिनीं। रणे रिपून् विक्षिप्याशु कल्याणी गृहमाविशेत्। बन्ध्या वामभुजे धृत्वा कृत्वा साधकपूजनं। पुत्रं लभेन्महादेवी साक्षात् वैश्रवणोपमान्। गुटिकैषा महादिव्या गोप्यकामफलप्रदा। साधकै सततं पूज्या साक्षात् दुर्गा स्वरूपिणी। योर्चयेत् साधको दुर्गां गुटिकां धारयेत् प्रिये। पठेत् वर्म शिवे मन्त्रं नाम साहस्रिकं परम्। अङ्गस्तोत्रं फलं तस्य देवी वक्ष्येऽधुना शृणु। वने राजकुले वापि दुर्भिक्षे शत्रुसङ्कटे ग्रह यक्ष पिशाचादि भूतप्रेत भये तथा वीरे विगतभिर्देवी सर्वत्र विजयी भवेत्। स्तम्भयेद् वायुसूर्यो च चन्द्रादीन् साधकोत्तमाः। मोहयेत् त्रिजगत्सद्य कान्ताश्चाकर्षयेत् ध्रुवम्। मारयेदखिलान् शत्रून् उच्चटयेच्च वैरिणाः। वशयेद्देवता सद्य किं पुनर्मानवान् शिवे। शमयेदखिलान् रोगान् मोहोत्पातानुपद्रवान्। किं किं न लभते वीरो दुर्गा पञ्चाङ्गपूजनात्। इदं रहस्यं दुर्गाया अष्टाक्षर्या महेश्वरी। सर्वसंसारतत्त्वं च मूलविद्यामयं परम्। महाचीनक्रमस्थानं साधकानां यशस्करम्। पठेत् सम्पूजयेद्दिव्या मन्त्रनाम सहस्रकम्। इदं सारं हि तन्त्राणां तत्त्वानां तत्त्वमुत्तमम्। दुर्गानाम सहस्रं तु तव भक्त्या प्रकाशितम्। अभक्ताय न दातव्यं गोप्तव्यं पशुसङ्कटे। अभक्तेभ्योऽपि पुत्रेभ्यो दत्त्वा नरकमाप्नुयात्। दीक्षिताय कुलीनाय गुरुभक्तिरताय च शान्ताय भक्तियुक्ताय देयं नाम सहस्रकम्। विना दानं न गृह्णीयात् न दद्यात् दक्षिणां विना। दत्त्वा गृहीत्यप्युभयो सिद्धिहानिर्भवेत् ध्रुवम्। इदं नाम सहस्रं तु गुप्तं गोप्यतमं शिवे। तव भक्त्या मया ख्यातं गोपनीयं स्वयोनिवत्। श्रीदेवी रहस्योक्तं श्री दुर्गा सहस्रनाम स्तोत्रं समाप्तम्।